Hare Krishna, everyone. We will be learning a new song on Lord Krishna in the year 2025. And his lyrics are Jaya Janardana, Krishna Radhika Pate, Jana Vimochana, Krishna Janma Mochana. Okay, it is a traditional song. We will learn to sing it. So let us begin. Repeat after me. First stanza. Jaya Janardana. Jai Jai Janardan. Krishna. Krishna. Radhikapate. Radhikapate. Jana Vimochana. Jana Vimochana. Krishna. Krishna. Janma Mochana. Janma Mochana. These two lines will be repeated after each stanza. So let us master this. Jaya Janardana Krishna Radhika Pate. Jai Janardana Krishna Radhika Pate. Jana Vimochana Krishna Janma Mochana. Janma Vimochana Krishna Janma Mochana. Both the lines together. Jaya Janardana Krishna Radhika Pate. Jana Vimochana Krishna Janma Mochana. Jai Janardana Krishna Radhika Pate. Jana Vimochana Janma Mochana. दोनों लाइन एक बार मैं गा के सिखाऊंगा, आपको सुनना है, सिर्फ दोहरा नहीं। उसके बाद हम लाइन बाय लाइन सिस्टमेटिकली हमेशा जैसा सीखें। First listen both the line. Jai Janardana Krishna Radhika पते, जन विमोचना कृष्णा जन्म मोचना। Now I will repeat line by line. So you have to sing after me each line twice. Jaya Janardana Krishna Radhika Pate. Jai Janardana Krishna Radhika Pate. Jaya Janardana Krishna Radhika Pate. Jai Janardana Krishna Radhika Pate. Jana Vimochana Krishna Janma Mochana. Jana Vimochana Janma Mochana. Jana Vimochana Krishna Janma Mochana. Jana Vimochana Janma Mochana. Both the lines together. Jaya Janardana Krishna Radhika Pate. Jana Vimochana Krishna Janma Mochana. Jai Janardana Krishna Radhika Pate. Jana Vimochana Krishna Janma Mochana. Second line also, I have put it in the same tune as the next stanza. Jaya Janardana Krishna Radhika Pate. Jana Vimochana Krishna Janma Mochana. Jai Janardana Krishna Radhika Pate. Jana Vimochana Krishna Janma Mochana. Let us learn first paragraph of four lines. Jaya Janardana Krishna. Jai Janardana Krishna. Radhika Pate. Radhika Pate. Jana Vimochana Krishna. Janma Vimochana Krishna. Janma Mochana, Janma Mochana, Garuda Vahana Krishna, Garuda Krishna, Gopikapate, Gopikapate, Nayana Mohana Krishna, Nayana Mohana Krishna, Neerajekshana. Neerajekshana. Line by line. Jai Janardhana Krishna Radhika Pate, Jai Janardhana Krishna Radhika Pate, Jana Vimochana Krishna Janma Mochana, Janma Mochana Krishna Janma Mochana, Garuda Vahana Krishna Gopika Pate, Garuda Vahana Krishna Gopika Pate, Nayana Mohana Krishna Neerajekshana, Nayana Mohana Krishna Neerajekshana. दो लाइन. जय जनार्दना कृष्णा राधिका पते, जन विमोचना कृष्णा जन्म मोचना, Jai Janardhana Krishna Radhika Pate, Jana Vimochana Krishna Janma Mochana. अभी ट्यून में शुरू नहीं हुई. गरुड़ वाहना कृष्णा गोपिका पते, नयन मोहना कृष्णा नीरजेक्षणा, Garuda Vahana Krishna Gopika Pate, Nayana Mohana Krishna Neerajekshana. पूरा श्लोक ध्यान से सुनकर दोहराना. जय जनार्दना कृष्णा राधिका पते, जन विमोचना कृष्णा जन्म मोचना, गरुड़ वाहना कृष्णा गोपिका पते, नयन मोहना कृष्णा नीरजेक्षणा। Jai Janardhana Radhika Pate, Krishna Janma Mochana, Garuda Vahana Krishna Gopika Pate, Nayana Mohana Krishna Neerajekshana. अभी पूरा ये श्लोक 4 लाइन वाला गा के सिखाऊंगा, तो आपको सिर्फ सुनना है. Then we will learn line by line. Jai Janardhana Krishna Radhika Pate, Jana Vimochana Krishna Janma Mochana, Garuda Vahana Krishna Gopika Pate, Nayana Mohana Krishna Neerajekshana. अभी सिर्फ थर्ड लाइन में हमको हाई पिच में लेना है और चौथा लाइन में फिर से नीचे उतरना. First 2 lines same as the beginning tune. Okay, so मेरे पीछे दोहरा. जय जनार्दना कृष्णा राधिका पते, Jai Janardhana Krishna Radhika Pate, Jai Janardhana Krishna Radhika Pate, Jai Janardhana Krishna Radhika Pate, Jana Vimochana Krishna Janma Mochana, Janma Mochana Krishna Janma Mochana, Jana Vimochana Krishna Janma Mochana, Janma Vimochana Krishna Mochana, Garuda Vahana Krishna Gopika Pate, Garuda Vahana Krishna Gopika Pate. ये लाइन ही हाई पिच में लेना. Garuda Vahana Krishna Gopika Pate, Garuda Vahana कृष्ण गोपिकापते। अभी फिर से नीचे उतरना। नयन मोहन कृष्ण नीरजेक्षण। नयन मोहन कृष्ण नीरजेक्षण। नयन मोहन कृष्ण नीरजेक्षण। नयन मोहन नीरजेक्षण। दो दो लाइन एक साथ। जय जनार्दन कृष्ण राधिका पते जन विमोचन कृष्ण जन्म मोचन। जय जनार्दन कृष्ण राधिका पते जन्म विमोचन कृष्ण जन्म मोचन। जय जनार्दन कृष्ण राधिका पते जन विमोचन कृष्ण जन्म मोचन। जय जनार्दन कृष्ण राधिका पते विमोचन कृष्ण जन्म मोचन। गरुड़ वाहन कृष्ण गोपिकापते नयन मोहन कृष्ण नीरजेक्षण। गरुड़ वाहन गोपिकापते मोहन मोहन। गरुड़ वाहन कृष्ण गोपिकापते नयन मोहन कृष्ण नीरजेक्षण। कृष्ण गोपिकापते नयन मोहन नीरजेक्षण। चारों लाइन एक साथ बोलेंगे। पहला मैं बोलूंगा, अच्छी से सुनकर आप दोहराना। जय जनार्दन कृष्ण राधिका पते जन विमोचन कृष्ण जन्म मोचन। गरुड़ वाहन कृष्ण गोपिका पते नयन मोहन कृष्ण नीरजेक्षण। जय जनार्दन कृष्ण राधिका पते जन विमोचन कृष्ण मोचन। करुण मोचन करुण वाहन गोपिका पते मोहन नीरजेक्षण। और एक बार अच्छे से सुनकर अच्छे से दोहरा। जय जनार्दन कृष्ण राधिका पते जन विमोचन कृष्ण जन्म मोचन। गरुड़ वाहन कृष्ण गोपिका पते नयन मोहन कृष्ण नीरजेक्षण। जय जनार्दन कृष्ण राधिका पते जन विमोचन जन्म मोचन। गरुड़ वाहन गोपिकापते मोहन नीरजेक्षण। Now जो पल्लवी है which is repeated after each stanza, उसे एक बार दोहराएंगे। दोनों लाइन एक साथ मैं बोल रहा हूँ, बाद में आप रिपीट करें। जय जनार्दन कृष्ण राधिका पते जन विमोचन कृष्ण जन्म मोचन। जय जनार्दन कृष्ण राधिका ते जन विमोचना विमोचना। जय जनार्दन कृष्ण राधिका पते जन विमोचन कृष्ण जन्म मोचन। जय जनार्दन कृष्ण राधिका पते विमोचन कृष्ण मोचन। नेक्स्ट स्टैंजा सीखेंगे, मेरे पीछे दोहराना। सुजन बांधवा कृष्ण, सुजन बांधवा कृष्ण, सुंदराकृते सुंदराकृते, मदन कोमला कृष्ण, मदन कोमला कृष्ण, माधव हरे, माधव हरे, वसुमती पते कृष्ण, वसुमती पते वासवानुजा, वासवानुजा, वरगुणाकरा कृष्ण, वरगुणाकरा कृष्ण, वैष्णवा कृते, वैष्णवा कृते। दो दो लाइन। सुजन बांधवा, I am sorry, line by line. Sujan Bandhava Krishna Sundara कृते, सुजन बांधवा कृष्ण सुंदरा कृते, मदन कोमला कृष्ण माधवा हरे, मदन कोमला माधवा हरे, वसुमती पते कृष्ण वासवानुजा, वसुमती पते वासवानुजा, वरगुणाकरा कृष्ण वैष्णवा कृते, वरगुणाकरा वैष्णवा कृते। दो दो लाइन। सुजन बांधवा कृष्ण सुंदरा कृते, मदन कोमला कृष्ण माधवा हरे, सुजन बांधवा कृष्ण सुंदरा कृते, मदन कोमला माधवा हरे, वसुमती पते कृष्ण वासवानुजा, वरगुणाकरा कृष्ण वैष्णवा कृते, वसुमती पते कृष्ण वासवानुजा, वरगुणाकरा कृष्ण वैष्णवा कृते। पूरा श्लोक। सुजन बांधवा कृष्ण सुंदरा कृते, मदन कोमला कृष्ण माधवा हरे, वसुमती पते कृष्ण वासवानुजा, वरगुणाकरा कृष्ण वैष्णवा कृते। सुजन बांधवा सुंदरा कृते, मदन कोमला कृष्ण माधवा हरे, वसुमती पते कृष्ण वासवानुजा, वरगुणाकरा कृष्ण वैष्णवा कृते। Let us learn this shloka tune in the same tune as the previous four line words. Repeat after me. Sujan Bandhava Krishna Sundara Krute, Sujan Bandhava Sundara Krute, Sujan Bandhava Krishna Sundara Krute, Sujan Bandhava Sundara Krute, Madan Komala Krishna Madhava Hare, Madan Komala Madhava Hare, Madan Komala Krishna Madhava Hare, Madan Komala Madhava Hare, वसुमती पते कृष्णा वासवानुज। वसुमती पते कृष्णवासवानुजा। वसुमती पते कृष्णा वासवानुजा। वसुमती पते कृष्णवासवानुजा। वरगुणाकर कृष्णा वैष्णवा कृते। वरगुणाकर वैष्णवा वरगुणाकर कृष्णा वैष्णवा कृते। वरगुणाकर वैष्णवा दो दो लाइन एक साथ। सुजन बांधवा कृष्णा सुंदरा कृते। मदन कोमला कृष्णा माधवा हरे। सुजन बांधवा सुंदरा कृते। मदन कोमला माधवा हरे। सुजन बांधवा कृष्णा सुंदरा कृते। मदन कोमला कृष्णा माधवा हरे। सुजन बांधवा सुंदरा कोमला माधवा कृष्णा माधवा हरे। वसुमती पते कृष्णा वासवानुजा। वरगुणाकर कृष्णा वैष्णवा कृते। वसुमती पते कृष्ण वासुवानुजा। वरगुणाकर कृष्ण वैष्णवा कृते। वसुमती पते कृष्णा वासवानुजा। वरगुणाकर कृष्णा वैष्णवा कृते। वसुमती वासुवानुजा। वरगुणाकर कृष्ण वैष्णवा कृते। एंटायर श्लोका ध्यान से सुनकर अच्छी तरह से दोहरा। सुजन बांधवा कृष्णा सुंदरा कृते। मदन कोमला कृष्णा माधवा हरे। वसुमती पते कृष्णा वासवानुजा। वरगुणाकर कृष्णा वैष्णवा कृते। सुजन बांधवा कृष्ण सुंदरा कृते। मदन कोमला कृष्ण माधवा हरे। वसुमती पते कृष्ण वासुवानुजा। रघुनाकर कृष्ण वैष्णवा कृते। सुजन बांधवा कृष्णा सुंदरा कृते। मदन कोमला कृष्णा माधवा हरे। वसुमती पते कृष्णा वासवानुजा। वरगुणाकर कृष्णा वैष्णवा कृते। सुजन बांधवा कृष्ण सुंदरा कृते। मदन कोमला माधवा हरे। वसुमती पते मती वासुवानुजा। कृष्ण कृते। Pallavi next. I will repeat both the lines. सुन के वापस दोहरा। जय जनार्दन कृष्णा राधिका पते। जन विमोचन कृष्ण जन्म मोचन। जय जनार्दन कृष्ण राधिकापते जन विमोचन जन्म मोचन। जय जनार्दन कृष्ण राधिकापते जन विमोचन कृष्ण जन्म मोचन। जय जनार्दन कृष्ण राधिकापते जन विमोचन कृष्ण जन्म मोचन। हरे कृष्णा। आज सीखा हुआ श्लोक एक बार मेरे से गाकर होगा, आप सिर्फ सुनना है, ओके, दोहराना नहीं। जय जनार्दन कृष्ण राधिकापते जन विमोचन कृष्ण जन्म मोचन। जय जनार्दन कृष्ण राधिकापते जन विमोचन कृष्ण जन्म मोचन। गरुड़ वाहन कृष्ण गोपिकापते नयन मोहन कृष्ण नीरजेक्षण। जय जनार्दन कृष्ण राधिकापते जन विमोचन कृष्ण जन्म मोचन। सुजन बांधवा कृष्ण सुंदर कृते मदन कोमला कृष्ण माधवा हरे। वसुमती पते कृष्ण वासवानुजा वरगुणाकर कृष्ण वैष्णवा कृते। जय जनार्दन कृष्ण राधिकापते जन विमोचन कृष्ण जन्म मोचन। Repeat after. Hare Krishna Hare Krishna Hare Krishna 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 Hare Hare Krishna Krishna Hare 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 Rama Hare Rama Hare Rama Hare Rama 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 Hare Hare Rama Rama Hare Hare. Hare Krishna Prabhuji, Sadhana. Hare Krishna Prabhuji.